एका बालिका उपविश्य स्वभाषत। अद्य का क्रीडा वर्तते? पश्यामि। ओहो, भारत पाकिस्तानी क्रीडा अस्ति इति भाति। हेलो महोदय, सुप्रभातम्। अहं केनरा ब्याङ्क् वदामि अस्मि। भवत्याः अधिकोष सेवाः किञ्चित् कालपर्यन्तं खण्डिताः कृता अस्ति, यत् भवत्याः KYC अप्डेशन् अवशिष्टम् अस्ति। एव वा? तर्हि मया किं कर्तव्यम् अधुना? अहम् इदानीमेव अप्डेशन् प्रक्रिया करोमि भवत्याः सौकर्यार्थं। महोदय, भवत्याः जङ्गमयन्त्रे OTP आगच्छति, तथा साक्षात् मां प्रति प्रेषयतु। आम् आम्, चलति चलति। महोदय, तर्हि वदतु OTP। 4513। बहु सम्यक्, क्याच् औट् अभवत्। अरे एतत् किम् अभवत्? मम अधिकोष्ठधनं कथं गतम्? बालिका अधिकोषागारं गच्छति। सुप्रभात महोदय, वयं भवत्याः सेवां कथं कर्तुं शक्नुमः? बालिका सर्वं कथयति। अधुनैव मम अधिकोष्ठधनं कथं गतम्? अहं तु न निष्कासितवती। महोदय, केनापि भवत्याः वञ्चना कृता इति भावयति। KYC अथवा अन्य कस्य अप्डेशन्स् कृते भवती संवादं कृतवती हा हन्त, हे परमेश्वर, किम् अभवत् इदम्? वा वा, अधुना तरेवम् iPhone प्राप्स्यामि। सखीं दूरवाणी करोति। हरि ओं राधिके, वदतु। भवती जानाति वा, अद्य अहम् एकं सन्देशं प्राप्तवती। तत्र एवं लिखितम् आसीत् यत् तत् चक्रं पूर्णं करोति चेत् भाग्यवान् विजेता iPhone प्राप्नोति इति। भवती जानाति वा, अहम् iPhone प्राप्तवती। किम्? एवं कथं? दृश्याः लिङ्क्स् न विश्वासार्हः। अयि भवतु नाम एवं किमपि नास्ति। अहं सा लिङ्क् 3 जनान् प्रति प्रेषयामि चेत् तत् iPhone गृहम् आगच्छति। अन्यच्च भवती अपि एतस्य लाभं स्वीकर्तुं शक्नोति। अयि राधिके, मम किमपि शृणोतु। नहि, आदौ भवती लिङ्क् उद्घाटयतु, सज्ञानं पूरयतु। भवतु, अस्मिन् तु यन्त्रसङ्ख्या तथा गृहसङ्केतं याचते भो। अहं तस्य प्रतिस्पन्दं दृष्टवती, सत्यमस्ति तत्। पश्य, iPhone आगच्छति चेत् गृहं सङ्केतः आवश्यकः वा न? भवती किमर्थम् अधिकं चिन्तयति? अस्माकं भाग्योदयः अभवत् अधुना। पश्यतु राधिके, भवती ददाति चेत् ददातु, अहं न करोमि किमपि। राधिकायाः जङ्गमयन्त्रं हैक् कृत्वा सा च रोदिति। जङ्गमयन्त्रं हैक् अभवत्। मम गोपसन्देशः प्रसुतः। किं करामि न जानामि। ईदृशः अपघाताः प्रतिदिनं भवन्ति। वयं मोहग्रस्ताः भवामः, तेन वयं वञ्चिताः भवामः। एतस्य कृते सावधानता आवश्यकी।